गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीन्नाम वित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्री गुरुभ्यो नमः हरिः ओम्। विजयलक्ष्मी रामचंद्र। ऊर्क्षमे चमचमे ऊर्क्षमे ശാന്തിമേ മുറിച്ച് ഊ വെച്ചില്ലയോ? ആ ഊർച്ചമേ Twice. Fourth അനുവാക്കം പേജ് ഊർ ഊർച്ചമേ ഊർച്ചമേ சான்ஸ்கிரிட்ல பேஜ் நம்பர் 89, தமிழ்ல என்ன பேஜ் நம்பர் தெரியல. சான்ஸ்கிரிட்ல 89 பேஜ் 102. 102. 102. ஓகே. ऊर्क्षमे ऊर्चमे ऊर्चमे चोनृताचमे सूनृताचमे सूनृताचमे पयश्चमे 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 रसश्चमे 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 घृतञ्चमे घृतं च मे घृतं च मे मधु च मे मधु च मे मधु च मे सग्दिश्च मे सक्तिश्च मे सक्तिश्च मे सपीतिश्च मे सपीतिश्च मे सपीतिश्च मे कृशिश्च मे कृशिश्च मे कृशिश्च मे वृष्टिश्च मे वृष्टिश्च मे वृष्टिश्च मे जैत्रञ्च मे चैत्रं च मे चैत्रं च मे औद्भिद्यञ्च मे औद्भिद्यं च मे औद्भिद्यं च मे रयिश्च मे रयिश्च मे रयिश्च मे रायश्च मे रायश्च मे रायश्च मे पुष्टञ्च मे पुष्टं च मे पुष्टं च मे पुष्टिश्च मे पुष्टिश्च मे पुष्टिश्च मे विभु च मे विभु च मे विभु च मे प्रभु च मे प्रभु च मे प्रभु च मे बहु च मे बहु च मे बहु च मे भूयश्च मे भूयश्च मे भूयश्च मे पूर्णञ्च मे पूर्णं च मे पूर्णं च मे पूर्णतरञ्च मे पूर्णतरं च मे पूर्णतरं च मे अक्षितिश्च मे अक्षितिश्च मे
अक्षितिश्च मे कूयवाश्च मे कूयवाश्च मे कूयवाश्च मे अन्नं च मे अन्नं च मे अन्नं च मे अक्षुच्च मे अक्षुञ्च मे अक्षुच्च मे अक्षुच्च मे अक्षुच्च मे अक्षुच्च मे व्रीहयश्च मे प्रीकयश्च मे प्रीकयश्च मे यश्च मे यव प्रीकयश्च मे यवाश्च मे यवाश्च मे यवाश्च मे माशाश्च मे माशाश्च मे माशाश्च मे माशाश्च मे तिलाश्च मे तिलाश्च मे तिलाश्च मे उद्गाश्च मे मुद्गाश्च मे मुद्गाश्च मे खल्वाश्च मे कल्वाश्च मे कल्वाश्च मे गोधूमाश्च मे गोधूमाश्च मे गोधूमाश्च मे असुराश्च मे मसुराश्च मे मसुराश्च मे प्रियङ्गवश्च मे प्रियङ्गवश्च मे प्रियङ्गवश्च मे अणवश्च मे अणवश्च मे अणवश्च मे श्यामाकाश्च मे श्यामाकाश्च मे श्यामाकाश्च मे नीवाराश्च मे नीवाराश्च मे नीवाराश्च मे विजयमाला ऊर्च मे ऊर्च मे ऊर्च मे सूनृता च मे शून्त्रदा च मे शून्त्रदा च मे सूनृता च मे शून्त्रदा च मे शून्त्रदा च मे सूनृता च मे शून्त्रदा च मे शून्त्रदा च मे पयश्च मे पयश्च मे पयश्च मे रसश्च मे रसश्च मे रसश्च मे कृतं च मे कृतं च मे कृतं च मे मधु च मे मधु च मे मधु च मे शक्तिश्च मे शक्ति च मे शक्ति च मे सपीतिश्च मे सबिदिच्च मे सबिदिच्च मे कृषिश्च मे कृषिश्च मे कृषिश्च मे वृष्टिश्च मे वृष्टिच्च मे वृष्टिच्च मे जैत्रं च मे जैत्रं च मे जैत्रं च मे औद्भिद्यं च मे औबित्यं च मे औबित्यं च मे रयिश्च मे रयिश्च मे
रयिश्च मे रायश्च मे रायश्च मे रायश्च मे पुष्टञ्च मे पुष्टञ्च मे पुष्टञ्च मे पुष्टिश्च मे पुष्टिश्च मे पुष्टिश्च मे विभुच मे विभुच मे विभुच मे प्रभुच मे प्रभुच मे प्रभुच मे बहुच मे बहुच मे बहुच मे भूयश्च मे भूयश्च मे भूयश्च मे पूर्णञ्च मे पूर्णञ्च मे पूर्णञ्च मे पूर्णतरञ्च मे पूर्णतरञ्च मे पूर्णतरञ्च मे अक्षितिश्च मे अक्षिदिश्च मे अक्षिदिश्च मे कूयवाश्च मे पूयवाश्च मे पूयवाश्च मे अन्नञ्च मे अन्नञ्च मे अन्नञ्च मे अक्षुच्च मे अक्षुश्च मे अक्षुश्च मे व्रीहयश्च मे व्रीहयश्च मे व्रीहयश्च मे यवाश्च मे यवाश्च मे यवाश्च मे माशाश्च मे पाशाश्च मे पाशाश्च मे तिलाश्च मे दिलाश्च मे दिलाश्च मे उद्गाश्च मे उत्काच मे उत्काच मे खल्वाश्च मे कल्वाश्च मे कल्वाश्च मे गोधूमाश्च मे गोधूमाश्च मे गोधूमाश्च मे असुराश्च मे असुराश्च मे असुराश्च मे प्रियङ्गवश्च मे प्रियङ्गवश्च मे प्रियङ्गवश्च मे अणवश्च मे अणवश्च मे अणवश्च मे श्यामाकाश्च मे श्यामागाच्छ मे श्यामागाच्छ मे नीवाराश्च मे नीवाराश्च मे नीवाराश्च मे वेंकट हरि ओम ऊर्च मे सूनृता च मे ऊर्च मे सूनृता च मे ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे पयश्च मे रसश्च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे घृतं च मे मधु च मे घृतं च मे मधु च मे सग्दिश्च मे सपीतिश्च मे सग्दिश्च मे सपीतिश्च मे सग्दिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे कृषिश्च मे
विष्टिश्च मे कृषिश्च मे वृष्टिश्च मे चैत्रं च औद्विध्यं च मे जैत्रं च औद्वित्यं च मे जैत्रं च औद्वित्यं च मे रयिश्च मे रायश्च मे रयिश्च मे रायश्च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे पुष्टं च मे पुष्टिश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे विभु च मे प्रभु च मे विभु च मे प्रभु च मे बाहु च मे भूयश्च मे बहु च मे भूयश्च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णं च मे पूर्णतरं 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 च मे अक्षितिश्च मे कुयवाश्च मे अक्षितिश्च मे कूयवाश्च मे अक्षितिश्च मे कूयवाश्च मे अन्नं च मे क्षुः च मे अन्नं च मे क्षुश्च मे अन्नं च मे क्षुश्च मे व्रीहयश्च मे यवाश्च मे व्रीहयश्च मे यवाश्च मे व्रीहयश्च मे यवाश्च मे पाशाश्च मे थिलाश्च मे माशाश्च मे तिलाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे मुद्गाश्च मे कल्वाश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे गोधूमाश्च मे मसूराश्च मे गोधूमाश्च मे मसूराश्च मे प्रियङ्कवश्च मे नवश्च मे प्रियङ्गवश्च मे नवश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे श्यामा श्यामाकाश्च मे नीवाराश्च मे श्यामाकाश्च मे नीवाराश्च मे మేమే సుల్లిపతిలా మేల్మే కీழ்మే సుల్లిపతిలా సుల్లిపతి यामिनी ऊर्च मे स्तूनृता च मे ऊर्क्षमे ऊर्क्षमे सुनृता च मे ऊर्क्षमे सुनृता च मे पयश्च मे रसश्च मे
पयश्च मे रसश्च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे घृतं च मे मधु च मे घृतं च मे मधु च मे सक्तिश्च मे सपीतिश्च मे सब्धिश्च मे सपीति सब्धिश्च मे सपीतिश्च मे सब्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे ऋषिश्च मे वृष्टिश्च मे ऋषिश्च मे वृष्टिश्च मे जैत्रं च औद्भिद्यं च मे चैत्रं च म औद्भिद्य चैत्रं च म औद्भिद्यं च मे चैत्रं च म औद्भिद्यं च मे रयिश्च मे रायश्च मे रयिश्च मे रायश्च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे पुष्टं च मे पुष्टं च मे पुष्टिश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे विभु च मे प्रभु च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे बहु च मे भूयश्च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे पूर्णं च मे पूर्णतरं च मे पूर्णं च मे पूर्णं च मे पूर्णतरं च मे अक्षितिश्च मे कुयवाश्च मे क्षितिश्च मे कूयवाश्च मे अक्षितिश्च मे कूयवाश्च मे अन्नं च मे क्षुत् च मे अन्नं च मे अन्नं च मे क्षुच्च मे अन्नं च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे व्रीहय व्रीहयश्च मे यवाश्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे आशाश्च मे तिलाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे मुद्गाश्च मे खल्वाश्च मे मुद्गाश्च मे मुद्गा मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे गोधूमाश्च मे मसुराश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे प्रियङ्गवश्च मे नवश्च मे प्रियङ्गवश्च मे नम प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे श्यामा श्यामाकाश्च मे नीवाराश्च मे श्यामाकाश्च मे नीवाराश्च मे थैंक यू राम हरिओम जी जी माशाश्च மே வந்து மே வந்து கீழையா
மாஷாஷ்டமி மேக்கு கீழே லைன் இருக்கணுமா? ஆமா போட்டுக்கோங்க, புக்ல இல்ல. மாஷாஷ்டமேக்கு மேக் கீழே போட்டு லைன் போட்டுக்கோங்க. யுவகேந்திரா ऊर्चमे सूनृता च मे वेंकटरामन मुन्नाடி வாங்க. ऊर्चमे सुनृता च मे ऊर्चमे सुनृता च मे पायश्च मे रसश्च मे पयश्च मे रसश्च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे घृतं च मे मधु च मे घृतं च मे मधु च मे सब्दिश्च मे सपेतिश्च मे सब्दिश्च मे सबीदिश्च मे सब्दिश्च मे सबीदिश्च मे कृषिश्च मे वृष्टिश्च मे ऋषिश्च मे वृष्टिश्च मे ऋषिश्च मे वृष्टिश्च मे चैत्रं च म औद्भिद्यं च मे चैत्रं च म औद्भिद्यं च मे चैत्रं च म औद्भिद्यं च मे रायश्च मे रायश्च मे रयिश्च मे रायश्च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे हेलो पुष्टं च मे पुष्टिश्च मे கேக்கல சுப்ராஜா, நீங்க சொல்றது கேக்கல. இப்போ ஓகே. पुष्टं च मे पुष्टिश्च मे पुष्टं च मे पुष्टिश्च मे पुष्टं च मे पुष्टिश्च मे भु च मे प्रभु च मे विभु च मे प्रभु च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे बहु च मे भूयश्च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे पूर्णं च मे पूर्णतरं च मे पूर्णं च मे पूर्णतरं च मे अक्षितिश्च मे कुयवाश्च मे अक्षितिश्च मे कूयवाश्च मे अक्षितिश्च मे कूयवाश्च मे अन्नं च मे सुच मे अन्नं च मे अक्षुश्च मे अन्नं च मे अक्षुश्च मे अन्नं च मे क्षुच्च मे अन्नं च मे शुश्च मे अन्नं च मे शुश्च मे व्रीहयश्च मे यवाश्च मे प्रिययश्च मे यवाश्च मे திருப்பி சவுண்ட் வரல பாரு. மாஷாஸ்ச மே माशाश्च मे तिलाश्च मे
பரவாயில்ல சொல்லுங்க, உங்க வாய் மூவ்மெண்ட் வச்சு தெரிஞ்சுக்கிறேன் சொல்றது. மாஷாஸ்சமே திலாஸ்சமே माशाश्चमे दिलाश्चमे माशाश्चमे दिलाश्चमे मुद्गाश्चमे खल्वाश्चमे मुक्ताश्चमे कल्वाश्चमे मुक्ताश्चमे कल्वाश्चमे मुद्गाश्चमे सिंगल इंटोनेशन डबल இல்ல. मुद्गाश्चमे खल्वाश्चमे मुद्गाश्चमे कल्वाश्चमे मुद्गाश्चमे कल्वाश्चमे गोधूमाश्चमे मसूराश्चमे गोधूमाश्चमे मसूराश्चमे गोधूमाश्चमे मसूराश्चमे प्रियंगवश्चमे नवश्चमे प्रियंगवश्चमे नवश्चमे प्रियंगवश्चमे नवश्चमे श्यामाकाश्चमे नीवाराश्चमे श्यामाकाश्चमे नीवाराश्चमे श्यामाकाश्चमे नीवाराश्चमे बालसुब्रमण्यम ई சொல்றான். ஜி அந்த மாஷாஷ்டமேக்கு அப்புறம் திலா ஆஷ்டமேல கடைசி சாக்கு மேலயும் லைன் இருக்குமா ஜி? பிகாஸ் திலா ஆஷ் இங்க புக்ல இருக்கு ஜி, சான்ஸ்கிரிட்ல சாக்கு மேல லைன் இருக்கு. எடுத்துருங்க. சாக்கு மேல லைன் கிடையாது லாஸ்ட். ऊर्चमे सूनृतात् ऊर्चमे सूनृता च मे पयश्च मे रसश्च मे ऊर्षमे सूर्दाक्ष मे भयश्च मे रसश्च मे ऊर्षमे सूर्दाक्ष मे भयक्ष मे रसश्च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे भयश्च मे रसश्च मे घृतञ्च मे मधु च मे भयश्च मे रसश्च मे घृतञ्च मे मधु च मे घृतं च मे मधु च मे सक्तिश्च मे सपीतिश्च मे घृतञ्च मे मधु च मे शक्तिञ्च मे सबीतिश्च मे घृतञ्च मे मधु च मे शक्तिश्च मे सबीतिश्च मे सक्तिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे शक्तिश्च मे सबीतिश्च मे घृतिश्च मे वृष्टिश्च मे शक्तिश्च मे सबीतिश्च मे घृतिश्च मे वृष्टिश्च मे कृष्टिश्च मे वृष्टिश्च मे जैत्रं च औद्भिद्यं च मे वृष्टिश्च मे वृक्षिश्च मे जैत्रञ्च महो विद्यञ्च मे वृष्टिञ्च मे वृत्तिश्च मे जैत्रञ्च महो वित्रञ्च मे जैत्रं च औद्भिद्यं च मे रयिश्च मे रायश्च मे जैत्रञ्च महा
पित्यञ्च मे रयिश्च मे राय च मे जैत्रञ्च महा पित्रञ्च मे रयित्रञ्च मे राय च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे रयिश्चञ्च मे राय च रयिस् मे रयिश्चञ्चலம் இல்ல வெறும் ரயஸ்சமே தான் ரயஸ்ச மே ராயஸ்ச மே புஷ்டஞ்ச மே புஷ்டிश्च मे रयिश्च मे राय च मे पुष्टश्च मे पुष्टिश्च मे रयिश्च मे राय च मे पुष्टञ्च मे पुष्टिश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभु च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभु च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे विभुच मे प्रभु च मे बहुच मे भूयश्च मे विभुच मे प्रभु च मे बहुच मे भूयश्च मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे बहुश्च मे भूयच मे पूर्णञ्च मे पूर्णतरञ्च मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे पूर्णतरन् पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कूयवाश्च मे पूर्णञ्च मे पूर्णश्च मे पूर्णञ्च मे दिदिक्ष मे कूयवाश्च मे पूर्णञ्च मे पूर्णतरञ्च मे चिचिक्ष मे कूयवाक्ष मे अक्षितिश्च मे कूयवाश्च मे नञ्च मे क्षुच्च मे अक्षिदिश्च मे कूयवाक्ष मे अन्नञ्च मे सक्षुक्ष मे अक्षितिश्च मे कूयवाश्च मे नञ्च मे क्षुच्च मे अक्षिदिक्ष मे कूयदाक्ष मे अन्नञ्च मे सक्षुक्ष मे Repeat. अन्नञ्च मे sorry अक्षिक्ष मे कूयवाक्ष मे अन्नञ्च मे सक्षक्षु मे Sakshu लवेरो चुक्ष में था क्षु मे इक शु च में okay? क्षुक्ष अन्नन मे अन्नन च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे अन्नञ्च मे सक्षक्ष मे वीर्यवाक्ष मे यवाक्ष मे सक्षक्ष मे व्रीयक्ष मे यवाक्ष मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे व्रीयहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे
व्रीयहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे माशाश्च मे तिलाश्च मे मुक्ताश्च मे कल्वाश्च मे माशाश्च मे तिलाश्च मे मुक्ताश्च मे कल्वाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे मुक्ताश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्कवश्च मे नवश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नभश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च नभश्च मे sorry प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे प्रियङ्गवश्च मे नभश्च मे श्यामाश्च मे नीवराश्च मे प्रियङ्गवश्च मे नभश्च मे श्यामाश्च मे नीवराश्च मे ब्रह्म तेजस्विनी இருக்கியா ब्रह्म இருக்கியா भुवनेश्वरी विश्वनाथ हरि ओम ऊर्क्ष मे सूनृता च मे पयश्च मे रसश्च मे ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे पयश्च मे रसश्च मे कृतं च मे मधुश्च मे पयश्च मे रसश्च मे कृतं च मे मधुश्च मे मधुश्च मे ल मधु च मे ओके घृतं च मे मधु च मे सग्दिश्च मे सपीतिश्च मे कृतं च मे मधु च मे शक्तिश्च मे सपीतिश्च मे कृतं च मे मधु च मे शक्तिश्च मे सपीतिश्च मे सग्दिश्च मे सपीतिश्च मे कृशिश्च मे वृष्टिश्च मे शक्तिश्च मे सपीतिश्च मे कृष्टिश्च मे वृष्टिश्च मे शक्तिश्च मे सपीतिश्च मे कृष्टिश्च मे वृष्टिश्च मे कृष्टिश्ல ட கிடையாது வெறும் ஷ மட்டும்தான் कृशिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे
कृषिश्च मे वृष्टिश्च मे जैत्रं च औद्भिद्यं च मे जैत्रं च औद्भिद्यं च मे रायश्च मे रायश्च मे जैत्रं च औद्भिद्यं च मे रयिश्च मे रायश्च मे जैत्रं च औद्भिद्यं च मे रयिश्च मे रायश्च मे रायश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे विभु च मे प्रभु च मे बाहु च मे भूयश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे बाहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णं च मे पूर्णतरं च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे अक्षितिश्च मे कूयवाश्च मे नं च मे क्षुच्च मे अक्षितिश्च मे कूयवाश्च मे अन्नं च मे अक्षुतिश्च मे अक्षुतिश्च मे कूयवाश्च मे अन्नं च मे क्षुच्च मे अन्नं च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे अन्नं च मे क्षुतिश्च मे व्रीहयश्च मे यवाश्च मे अन्नं च मे क्षुतिश्च मे व्रीहयश्च मे यवाश्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे थिलाश्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे
माषाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसूराश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसूराश्च मे मुग्धाश्च मे कल्वाश्च मे गोधूमाश्च मे मसूराश्च मे गोधूमाश्च मे मसूराश्च मे प्रियङ्कवश्च मे नवश्च मे गोधूमाश्च मे मसूराश्च मे प्रियङ्कवश्च मे नवश्च मे गोधूमाश्च मे मसूराश्च मे प्रियङ्कवश्च मे नवश्च मे प्रियङ्कवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे बालमुरली कृष्ण टीके ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे ऊक्ष मे सूनृता च मे यशश्च पयश्च मे रसश्च मे ऊक्ष मे सूनृता च मे पयश्च मे रसश्च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे पयश्च मे रसश्च मे ऋतं च मे मधु च मे पयश्च मे रसश्च मे ऋतं च मे मधु च मे घृतं च मे मधु च मे सक्तिश्च मे सपेतिश्च मे घृतं च मे मधु च मे सक्तिश्च मे सपीतिश्च मे घृतं च मे मधु च मे सक्तिश्च मे सपीतिश्च मे सक्तिश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे सक्तिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे सक्तिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे कृषिश्च मे वृष्टिश्च मे झैत्रं च औद्भिद्यं च मे कृषिश्च मे वृष्टिश्च मे चैत्रं च औद्भिद्यं च मे कृषिश्च मे वृष्टिश्च मे चैत्रं च औद्भिद्यं च मे झैत्रं च औद्भिद्यं च मे रयिश्च मे रायश्च मे चैत्रं च औद्भिद्यं च मे रयिश्च मे रायश्च मे चैत्रं च औद्भिद्यं च मे रयिश्च मे रायश्च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे
प्रभु च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पुष्टं च मे पुष्टिश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे अक्षितिश्च मे कूयवाश्च मे नं च मे क्षुच्च मे अक्षितिश्च मे कूयवाश्च मे नं च मे क्षुच्च मे अक्षितिश्च मे कूयवाश्च मे नं च मे क्षुच्च मे अन्नं च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे अन्नं च मे क्षुक्श्च मे व्रीहयश्च मे यवाश्च मे अन्नं च मे क्षुक्श्च मे व्रीहयश्च मे यवाश्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्कवश्च मे नवश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्कवश्च मे नवश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्कवश्च मे नवश्च मे प्रियङ्कवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे प्रियङ्कवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे प्रियङ्कवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे ఓకే పారాగ్రాఫ్ కష్టం వరకు కొంచెం
இல்ல குருஜி குருஜி கொஞ்சம் சமக்கமா ரொம்ப கஷ்டமா இருக்கு குருஜி. பிகாஸ் ஸ்வரா அப் டவுன் போறது சாண்டிங் பண்ணாக்க ரொம்ப கஷ்டமா இருக்கு. அட்லீஸ்ட் ருத்ரம் கொஞ்சம் சொல்ல முடியும். இது சும்மா எனக்கு கொஞ்சம் கஷ்டமா இருக்கு. பிராக்டிஸ் பிகாஸ் பண்ணுங்க. ஸ்வரா ஒரு ஆமா பிரெத் கண்ட்ரோல் வர மாட்டேங்கிறது எனக்கு. மெதுவா சொல்லுங்க. ப்ராப்ளம். அவசரம் சொல்லுங்க. அவசரமா சொல்லாதீங்க, மெதுவா சொல்லுங்க. பிகாஸ் இல்ல எக்ஸ்பீரியன்ஸ் ஃபர்ஸ்ட் அனுவாக்கம் 3 ஸ்வரம் டவுன் இருக்கு, தென் அப் இருக்கு, அப்படி போறது கொஞ்சம் எக்ஸ்பீரியன்ஸ் நிறைய சொல்றேன். கேளுங்க. நிறைய கேளுங்க, பிராக்டிஸ் பண்ணுங்க, இட் வில் கம். ஓகே, நாளைக்கு கண்டினியூ பண்ணுவோமா? ரெக்கார்டிங் அனுப்புறேன், கேளுங்க கிளாஸ்க்கு. சரியா? ஓம் சாந்தி சாந்தி சாந்தி. யதக்ஷர பதப்ரஷ்டம் மாத்ராஹீனம் து யத் பவேத் தத்சர்வம் க்ஷம்யதாம் தேவநாராயண நமோஸ்துதே. விசர்க பிந்து மாத்ராணி பதபாதாக்ஷராணி ச न्यूनानि चातिरिक्तानि समक्ष्म पुरुषोत्तमा. अन्यथा शरणं नास्ति, त्वमेव शरणं मम. तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर. हरिः ओम तत्सत्. ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ओम शांति शांति शांतिः. हरिः ओम श्री गुरुभ्यो नमः. हरिः ओम. हरि ओम। धन्यवादः। हरि ओम। नमस्कार गुरुजी। हरि ओम. हरि ओम जी। हरि ओम. हरि ओम। हरि ओम जी। हरि ओम.